ज्योतिः परिक्षताः सविता प्रसुवातितान्न जुञ्जते मन उत जुञ्जते धियो विप्राभ्यस्य बृहतो विपश्चिताः विहोत्रादधेवयुना विदेक इन्महि एवस्य सवितुः परिष्टुतिः जुषेवां ब्रह्म पूर्व्यन्नमो विश्लोक एतुपथ्ये वसूरेः श्रेण्वन्तु विश्वे अमृतस्य पुत्रा आये धामानि दिव्यानि कस्तुः यस्य प्रयाणमन्वन्य इद्ययुर्देव देवस्य महिमा नमोजसा जहापार्थिवानि विममे स एतशोरजागुषि देवाः सविता महित्वना देव सविताः प्रसूवयज्ञं प्रसूवयज्ञपतिं भगाय दिव्यो गन्धर्वाः केतपुः केतन्नाः पुनादुवाचस्पतिर्वाचन्नाः स्वदतु इमन्नो देव सवितर्जज्ञं प्रणय देवाभ्यग्गु सखेविदग्गु सत्राजितं धनजितग्गु स्वज्जितं रेचास्तोमग्गु समर्थय गायत्रेण रथान्तरं रेहग्गा यत्र वर्तति स्वाहा देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् आददे गायत्रेण छन्दसाङ्गिरस्वत्रे दिव्याः सदस्तादग्निं पुरीख्यमङ्गिरस्वदा भरत्रैष्टुवेन छन्दसाङ्गिरस्वत अभ्रीरस्वदा
नप्पाच्यवानक्तु सर्वा मृगो विधूनुते अग्निग्तो सहस्ते महति चक्षुषा निचिकीखते आक्रम्यपाचिन् पृथिवीमग्निमिच्छरुचात्वम् भूम्यावृत्वा यनो ब्रूहि जताः खनेमतं वयम् यौस्ते पृष्ठं पृथिवी सदस्थमात्मान्तरिक्षगु समुद्रो जोनिः भिक्षाय चक्षुषा त्वमभितिष्ठ प्रेतन्यताः उत्क्राममहते सौभगायास्मादास्पानाद्रविणोदापाचिन्न वयगुस्याम सुमतौ प्रेतिभ्यानन्द उपस्थे अस्याः उदक्रमिद्रविणोदापाच्यपाकाः सुलोकगो सुकृतं पृथिव्याम् ततः तदेव सुप्रतीकमग्निपुष्पो रुहाणा अधिनाकमुत्तमम् आत्वाधिगर्मिमनसा वेदेन प्रतीक्षीयन्तं भुवना निर्विश्वा रेतुर्गिरष्टाद्वयसा देहन्तं व्यतिष्ठमन्वै रहसन्त्रेशानम् आविश्वतः प्रत्यञ्जन्यरक्षसा मनसा तज्जुखेत मर्जस्वी स्त्रेहयद्वर्णो अग्निर्नाभिप्रेषेतन्वा जड्भुराणः कविराजपतिः कविरग्निरेहव्यान्नक्रमीत दशरत्नानिता सुखे परित्वाग्ने पुरं भयं विप्रक्तु सहस्य धीमहि द्रेकद्वर्णं दिवे दिवे हन्तारं भङ्गुरावताम् त्वमग्नेद्युभिस्त्वमाशु शुक्षणिस्त्वमद्भ्यस्त्वमश्मनस्परि त्वं करेभ्यस्त्वमोकरेभ्यस्त्वन्द्रेणान्द्रेपदे जायसे शुचिः देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् पृथिव्याः सदस्थादग्निं पूरीक्षमङ्गिरस्वत्खनानि ज्योतिक्मन्तन्त्वाग्ने सुप्रतीकमजस्रेण भानुना दीज्यतम् शिवं प्रजाभ्यो ऋक्ु सन्तं पृथिव्याः सदस्थादग्निं पूरीक्षमङ्गिरस्वत्खनामः अपां पृष्ठमसि जोनिरग्नेः समुद्रमभितः बिन्वमानम् वर्तमानो महाम् आचपुखरे दिवो मात्रया परिम्ना प्रतस्व शर्म च स्तोभर्म च स्तोच्छिद्रे बहुले उभे व्यचस्वती सम्पसाधामृतमग्निं पूरीक्षम् सम्पसाधाकुस्वर्भिदा सवीचि पुरसात्मना अग्निमन्तर्परीक्षन्ति ज्योतिक्मन्तमजस्रभित पूरीक्षोऽसि विश्वभरा अथर्वात्वा प्रथमो निरमन्थदग्ने त्वामग्ने मुखरादद्यथर्वा निरमन्थत मूर्ध्नो विश्वस्य भागवतः तं त्वादध्यङ्ग्रेतिः पुत्र ईहे अथर्वणः वृत्रहणं पुरन्तरम् तं
तमः विधूममग्ने अरुहं नियेध्यस्रेज प्रशस्तदरे शतम् अपो देवी रूपस्रेज मधुमति रयक्ष्माय प्रजाभ्यः तासामास्थानादुज्जिहता मोक्षधयः सुपिप्पलाः सन्तेर्वायुर्मातरिष्वा दधातुत्तानाय हृदयञ्जलिकस्तम् यो देवानां चरसि प्राणते न कस्मै देवपकरस्तु तुभ्यम् सुजातो ज्योतिषा सह शर्मभ्वरु तमासरत् स्वाहा वासो अग्ने विश्वरूपगो संव्ययस्वविभावसो उदुतिष्ठस्व द्वारावाणो देव्या धिया द्वेषे च भासा बृहता सुशुक्वनिराग्ने जारिषु षष्टिभिः ऊर्ध्व ऊकुन उदये तिष्ठा देवो न सविता ऊर्ध्वोऽवाजस्य सनिता जदञ्जिभिर्वागद्भिर्विभयामहे स जातो गर्भो असिरो दस्योरग्ने चारुर्विवृत ओकधीको चित्राः शिशुः परितमाद्दुःशक्तुन्त्रमात्रेभ्यो अधिकनिक्रदत्ताः स्थिरो भव बिड्वङ्ग आशुर्भव वाज्यवन्न प्रेतुर्भव सुखदस्त्वमग्नेः पुरीकवाहनः शिवो भव प्रजाभ्यो मानुषिभ्यस्त्वमङ्गिरः माद्या वा पृथिवी अभिशोचिर्मान्तरिक्षं मा वनस्पतिन्न प्रैतुवाजिकनिक्रदन्ना न तत्रासवः पक्वा वरन्नग्निं पुरीख्यं मा पाद्यायुकाः पुरा वृखाग्निं वृकणं वरन्नपाङ्गर्भगो समुद्रियम् अग्न आयाभितये रेतको सत्यमग्निं पुरीख्यमङ्गिरस्वधरामः ओकदयः प्रतिमो दध्वमग्निमेतको शिवमायन्तमभ्यत्र जिह्वाः यस्यन् विश्वा अनिरा अमीवा निषीदन्नो अपदुर्मतिञ्जलि ओकदयः प्रतिगृहीतभुक्पवतीः सुपिप्पलाः अयं वो गर्भरित्रियः रत्नको सदस्थमासदत विपारसा प्रेतुनाशो शुचानो वादस्वद्विपो रक्षसो अमीवाः सुशर्मणो बृहतः शर्मणि स्यामग्नेरहतु सुहवस्य प्रभीतौ आपोरिष्ठामयो भुवस्थान ऊर्जे दधातन महेरणाय चक्षसे जो आहा शिवतमो रसस्तस्य वा जयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो
विश्वास्त्वा धूपयन्तु जागते नक्षन्तसाङ्गिरस्वद्विश्वेत्वा देवा वैश्वानरा धूपयन्त्वा विष्णुवे नक्षन्तसाङ्गिरस्वदिन्द्रस्वा धूपयतु वरुणस्वा धूपयतु विष्णुस्वा धूपयतु हरितिष्ठा देवी विश्वदेव्यावती पृथिव्याः सदस्ते अन्वीरस्वत्खनत्ववटदेवानान्त्वा पत्नीर्देवीर्विश्वदेव्यावतीः पृथिव्याः सदस्ते अन्वीरस्वद्दधतु ते दिगनास्त्वा देवीर्विश्वदेव्यावतीः पृथिव्याः सदस्ते अंगिरस्वदभिन्दता मुखे वरुत्रीष्वा देवीर्विश्वदेव्यावतीः पृथिव्याः सदस्ते अंगिरस्वच्छ्रपयन्तु खेन्नास्त्वा देवीर्विश्वदेव्यावतीः पृथिव्याः सदस्ते अंगिरस्वत्पचन्तु खे जनयस्वाच्छिन्नपत्रा देवीर्विश्वदेव्यावतीः पृथिव्याः सदस्ते अंगिरस्वत्पचन्तु खे मित्रस्य च रेखणीभृतोः देवस्य सानसि द्युम्नं चित्रश्रवस्तमम् देवस्था सवितोद्भवतु सुपाणिः स्वं नुरिः सुबाहुरुतशक्त्या अभ्यर्थमाना पृथिव्यामाशा दिश आपृण उत्थाय बृहति भवोदुतिष्ठध्रुवात्वम् मित्रैकान्तपुखां परिददाम्यविद्या एकामाभेति वसवस्त्वाच्छृण्वन्तु गायत्रेण छन्दसाङ्गिरस्वपुत्रास्त्वाच्छृण्वन्तु त्रैष्टुवेन छन्दसाङ्गिरस्वरादित्यास्त्वाच्छृण्वन्तु जागतेन छन्दसाङ्गिरस्वविश्वेत्वा देवा वैश्वानरा आच्छृण्वन्त्वा विष्णुवेन छन्दसाङ्गिरस्वत आपूतिमग्निं प्रयुजतु स्वाहा मनो मेधामग्निं प्रयुजतु स्वाहा चित्तं विज्ञातमग्निं प्रयुजतु स्वाहा वाचो विभृतिमग्निं प्रयुजतु स्वाहा प्रजापतये मनवे स्वाहा नरे वैश्वानराय स्वाहा विश्वो देवस्य नेतुर्मतो भूरितसख्यम् विश्वोराय विकुज्यतिद्युम्नं प्रणीत पुक्षसे स्वाहा मासु वित्ता मासुरिकों वरिष्णुवीरयस्वसु अग्निश्चेदं करिष्यतः दृढो स्वदेवी पृथिवी स्वस्तय आसुरी माया स्वदया कृतासि जुष्टं देवेभ्य इदमस्तु हव्यमरिष्टात्वमुदिः जन्मे अस्मिन् ब्रह्मः सर्पिरा सुतिः प्रत्नो होता वरेण्यः सहस्रपुत्रो अद्भुतः परस्या अभिसंगतो वराव अभ्यातर जत्राहमस्मिताव अव परमस्याः परावतोरो हिनश्वरिहागहि पुरीक्षाः पुरप्रियो मे त्वन्तरा मेधाः जगग्ने कानि कानि चिदाते दारूणि दद्मसि सर्वन्तदस्तु ते भेतान्तर्जुभस्वजविष्ट जगत्युपजिह्विका जगवम्रो अभिसर्पति सर्वन्तदस्तु ते भेतान्तर्जुभस्वजविष्ट अहरहर प्रयागं हरन्तोश्वाय वतिष्ठते घासमस्मै प्रायस्वोकेन समिधा मदन्तोऽग्ने माते प्रतिवेशारिधाम नाभा पृथिव्याः समिधाने अग्नौरायस्वोधाय बृहते मदं बृहदुत्थं च यत्र
शीतं बीजं बलम् सद्घोषितं क्षत्रं जिष्णुस्याहमस्मि पुरोहितः उदेवां बाहु अगिरमुत्पत्सो अधो बलम् क्षीणो मे ब्रह्मणा मित्रानुन्नया विश्वाौ अहम् अन्नपतेन्नस्य नो वे जनमीवस्य सुमिनः प्रप्रदातारन्तारिभुर्जन्म देहि द्विपदे चतुष्पदे हरिः ॐ